अस्तौ प्रक्षालनम् गोविन्दाय नमो नमः। ॐ यपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षम् स वा याभ्यन्तरः सुधि। ॐ पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनादु पुण्डरीकाक्षः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिजतो यतः समीहसे ततो नो अभयम् कुरु सन्नः गुरुप्रजाभ्यो भयम् नः पशुभ्यः सुशान्तिर्भवतो। श्रीमन्महागणाधिपतये नमः। विश्वेशम् माधवम् दुण्डिम् दण्डपाणिम् च भैरवम् वन्दे काशीम् गुहाम् गङ्गाम् भवानीमणिकर्णिकाम् वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा। विनायकम् गुरुम् भानुर्ब्रह्म विष्णुर्महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये सिद्धिबुद्धिसहिताय स्वस्ति श्रीमन्महागणाधिपतये नमः। सङ्कल्पः हस्ते जलाक्षतभुजपाणिम्